माहातमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा ऊहान्या देवताः भूरिव अयं लोकः अंतरिक्षं। हरिचन्द्र सहोदरि श्री महालक्ष्मी हरिदेवेरि क्षीराब्धि कन्या सौभाग्यदायिनि श्री अष्टलक्ष्मी। श्रीमाता श्री महाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्ड सम्भूता देवकार्य समुद्यता उद्यद्भानु सहस्राभा चतुर्बाहु समन्विता रागस्वरूप पाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षु कोदण्डा पञ्चतन्मात्र सायका निजारुण प्रभापूर मज्जद् ब्रह्माण्ड मण्डला।